21வது தசகம். பூகண்டங்களில் பகவதாராதனை. மோட்சாப்தி ராகம். மத்யோத்பவே புவயிலாவிருதநாம்னி வர்ஷே கௌரி பிரதான வனிதா ஜனமாத்ரபாஜி சர்வேண மந்திரனுதிபிஸ் சமுபாஸ்யமானம் சங்கர்ஷணாத்மகம் அதீஸ்வர சம்ஸ்ரயே த்வாம். பத்ராஸ்வநாமகைலாவிருதபூர்வவர்ஷே பத்ரஸ்ரவோர்பிர் ऋषिभिः परिणूयमानं कल्पान्तकूटनिकमोत्तरणप्रवीणं ध्यायामि देवहयसीक्षधनं भवन्तं ध्यायामि दक्षिणगते हरिवर्षवर्षे प्रह्लादमुख्यपुरुषैः परिसेव्यमाणम् उत्तुङ्गशान्तधवलाकृतिमेकसुत्त ज्ञानप्रदानं नरहरिं भवन्तं। वर्षे प्रतीचि ललितात्मनि केतुमाले लीला विशेषललित स्मितशोभनाङ्गं लक्ष्म्या प्रजापति सुदैश्च निषेव्यमाणं तस्या प्रियाय धृतकामं धनुं भजे त्वं। रम्ये प्युतीचि खलु रम्यकनाम्नि वर्षे तद्वर्षनाथमनुवर्य सपर्श्यमाणं भक्तैकवत्सलमामत्सर हृतत्सुपान्तं मत्स्याकृतिं भुवननाथ भजे भवन्तं। वर्षे हिरण्मय समाह्वयम् औत्तराकम् आसीनमधृति कर्मटकामटाङ्गं संसेविते पितृगणप्रवरोर्यमायं तं त्वां भजामि भगवन् परचिन्मयात्मन्। किञ्चोत्तरेषु कुरुषु प्रियया तरण्या संसेवितो महित मन्त्रनुतिभिप्रभेदैः दंष्ट्राक्रकृष्टकनभृष्टकरिष्टवर्ष्म त्वं पाहि विज्ञनुत यज्ञवराहमूर्ते। यां यां दिशं भजति किं पुरुषाख्यवर्षे संसेवितो हनुमता दृढभक्तिभाजा सीतापि राम परमाद्भुतरूपशाली रामात्मकः परिलसन् परिपाहि विष्णो। श्रीनारदेन सह भारतकण्ठमुख्यैः त्वं साङ्ख्ययोगनुदिभिः समुपास्यमानः आकल्पकालमिह साधुजनाभिरक्षि नारायणो नरसक परिपाहि भूमन्। लाक्षेर्करूपमयी साल्मलैन्दुरूपं द्वीपे भजन्ति कुशनामानि वह्निरूपं क्रौञ्चेम्बुरुमत वायुमयं च शाके तां ब्रह्मरूपं मयि पुष्करनाम्नि लोकाः। सर्वै ध्रुवातिपिरुटुप्रकरैर्गृहैश्च पुच्छातिकेष्ववयवेष्वपि कल्प्यमानैः त्वं सिंसुमारवपुषा महदामुपास्य सन्ध्यासुनृन्दिनरकं मम सिन्धुसायिन् पादालमूलपुविशेषधनुं भवन्तं लोलैककुण्डलविराजि सहस्रशीर्षं नीलाम्बरं धृतहलं भुजङ्गाङ्गनाभिः जुष्टं भजे हरकथान् कुरुकेहनाथ। सर्वत्र गोविन्दनाम सङ्कीर्तनं गोविन्द गोविन्द।